सर्वत्र गोविन्दनामसङ्कीर्तनम्। गोविन्द गोविन्द नारायण किल गुरु भगवन् नमस्ते। 77வது தசகம் உபஸ்லோகோத்பத்தி வர்ணனம். முதல் ஸ்லோகம். सैरन्ध्रयास्तदनुचिरं स्मरातुराया यातो भूसुललित मुद्धवेन सार्धम् आवासं त्वदुपगमोत्सवं सदैव ध्यायन्त्या प्रतिदिन वाससज्जिकायाः. இரண்டாவது ஸ்லோகம். उपगते त्वयि पूर्णमनोरथां प्रमदसम्भ्रमकं प्रपयोधरां विविधमाननमादधतीं मुदा रहसितां रमयां च दृशे सुखम्. மூன்றாவது ஸ்லோகம். पृष्टावरं पुनरसा ववृणोद्वराकी भूयस्त्वया सुरतमेव निशान्तरेषु सायुज्यमस्त्विति वदेत् बुध एव कामम् सामीप्यमस्त्वनिशमित्यपि नाब्रवीत् किम्. நான்காவது ஸ்லோகம். ततो भवान् देव निशासु कासुचित् मृगीदृशं तां निभृतं विनोदयन् अदादुपश्लोक इति श्रुतं सुतं स नारदास्तात्वत तन्त्रविद्भवौ. ஐந்தாவது ஸ்லோகம். अक्रूरमन्दिरमितोऽथ बलोद्धवाभ्याम् अभ्यर्चितो बहुनुतो मुदितेन तेन येनं विसृज्य विपिनागत पाण्डवेय वृत्तं विवेधित तथा धृतराष्ट्रचेष्टाम्. ஆறாவது ஸ்லோகம். विगाता जामातुः परमसुहृदो भोजनृपतेः जरासन्धेरुन्धति अनवधिरुषान्धेथ मथुराम् रथाद्यैर्दौर्लभ्यै कतिपय बलस्त्वं बलयुतः त्रयोविंशत्यक्षौहिणी तदुपनीतं समहृताः. ஏழாவது ஸ்லோகம். बद्धं बलादथ बलेन बलोत्तरं त्वं भूयो बलोद्यमरसेन मुमोचिथैनं निःशेष दिग्जय समाहृत कृतविश्वसैन्यात् कोऽन्यस्ततो हि बलपौरुषवांस्तदानीम्. எட்டாவது ஸ்லோகம். भग्नसलग्नहृदयोऽपि नृपै प्रणुन्नो युद्धं त्वया व्यधित षोडशकृत्वयेवम् अक्षौहिणी शिव शिवास्य जगन्थ विष्णो सम्भूय सैकनवति त्रिशतं तदानीम्. ஒன்பதாவது ஸ்லோகம். अष्टादशेस्य समरे समुपेयुषि त्वं दृष्ट्वा पुरोत्थयवनं यवनत्रिकोट्या त्वष्ट्रा विधाप्य पुरमाशु पयोधि मध्ये तत्राथ योगबलत स्वजनाननैषीः. பத்தாவது ஸ்லோகம். पद्भ्यां त्वं पद्ममाली चकित इव पुरान् निर्गतो धावमानो म्रेचेशेनानुयातो वधसुकृतविहीनेन शैलेन्यलैषीः सुप्तेनाङ्ग्रह्याह्यतेन द्रुतमथ मुचुकुन्देन भस्मीकृतेऽस्मिन् भूपा यास्मै गुहान्ते। सुललित वपुषा तस्थिषे भक्तिभाजे। 11வது ஸ்லோகம். ऐक्ष्वाकोऽहं विरक्तोऽस्मि अखिल नृपसुखे त्वत्प्रसादैककाङ्क्षी हा देवीति स्तुवन्तं वरविततिषुतं निःस्पृहं वीक्ष्य हृष्यन् मुक्तेस्तुल्यां च भक्तिं धुतसकलमलं मोक्षमप्याशु दत्त्वा कार्यं हिंसा विशुद्ध्यै तप इति च तदा प्रार्थलोक प्रतीत्यै। கடைசி ஸ்லோகம் 12வது ஸ்லோகம். तदनु मथुरां गत्वा हत्वा च मुं यवनाहृतां मगधपतिना मार्गे सैन्यै पुरेव निवारितः चरमविजयं दर्पायास्मै प्रदाय पलायितो जलधिनगरीं यातो वातालयेश्वर पाहि माम्। ॐ सर्वत्र गोविन्द नाम संकीर्तनम्। गोविन्द गोविन्द नारायणाखिल गुरु भगवन् नमस्ते। ॐ।